ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः ज्योतिरसिते ज्योतिदेवो वत्सवितोत्तुनात्वच्चित्रेण पवित्रेण वसो सूर्यश्च रश्मिः घोरेभ्यो घोरेभ्यो घोरघोरतेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मधुवातारदायते मदक्षरन्तसिन्धवः माध्वेर्नः सन्तोषधीः मधुनक्तमुदोषति मधुमत्वात्मकुम्भजः प्रपिता मधुमान् वनस्पतिर्मधुमागमस्तु सूर्यः माध्वेर्गावो भवन्तु नः महादेवाय धीमहि